Please like and subscribe to Nisha's Classics and press the bell icon. Om as sri mallhari martand bhairav stotram bhairava ochu namo martanda महिमाय त्रिधामनेश नमो नमः मृतोद्धारण दक्षाय गर्भोद्धरण हेतवे तेजसाम केतवे तुभ्यं हेतवे जगतामपि हिरण्यगर्भ रूपाय धिप्रणोदाय ते नमः ओङ्कारव्याहृतिस्थाय महावीराय ते नमः वीरेशाय नमस्तुभ्यं क्षेत्रेशाय नमो नमः वेदार्थाय च वेदाय वेदगर्भाय शम्भवे विश्वामित्राय सूर्याय सूरये परमात्मने महाभैरवरूपाय भैरवानन्ददायिने द्विविद्वान्तध्वंसाय महामोहविनाशिने मायान्धकारनाशाय चक्षुस्तिविरभञ्जिने मन्त्राय मन्त्ररूपाय मन्त्राक्षरविचारिणे मन्त्रवाचाय देवाय महामन्त्रार्थदायिने यन्त्राय यन्त्ररूपाय यन्त्रस्थाय यमायते यन्त्रेर्नियन्त्रैर्नियमैर्यमीनां फलदाय च अज्ञानतिमिरध्वंसकारिणे क्लेशहारिणे महापातकहर्त्रे च महाभयविनाशिने भयदाय सुशीलाय बिहत्सा चौद्रा भीताभय्रदिने तेजस्वी तेजोपा चंडा ग्रा ते नम बीजा बीज ते नम क्रोधभर्गाय देवाय लोकभर्गाय हाभर्गाय वे तुभ्यं ज्ञानभर्गायते नमः घोरभर्गाय ते तुभ्यं भीतिभर्गायते नमः सुशोकाय विशोकाय ज्ञानभर्गायते नमः तत्त्वभर्गाय देवाय मनोभर्गाय दारिद्रदुखभर्ग काम भर्गाय न साय ताभर्गाय जगदात्मने अतिदुर्वासना भर्ग नमस्ते भैरवात्मने ध्याति भर्गभर्गायसे भर्ग भर्ग नमः रोगभर्गाय देवाय पापभर्गाय ते नमः महापातकभर्गाय ह्युपपातकभर्गिणे महानिरयभर्गाय भर्गाय नृत्तभर्गाय ते नमः क्लेशभर्गाय देवाय भौतिकघ्नाय ते नमः मृत् ुभर्गाय देवाय दुर्गभर्गाय ते नमः ध्यानाध्यायन्ति यद्भर्गं यमिन नाथाय भर्गनाथाय भर्ग, भर्गाय सततं नमः वीरवीरेश देवेश नमस्ते स्तुत्रिधामक महामार्ताण्डवरदः सर्वाभयवरप्रद नमो वीराधिवीरेश सूर्यचन्द्रातिधामक अग्निधामातिधाम्ने च महामार्ताण्डते नमः वीरातिवीरवीरेश घोरघोरार्तिघोरक महामार्ताण्डदेवेश भूयो भूयो नमो नमः इति श्रीमल्हारीमार्तण्डभैरवस्तोत्रं सम्पूर्णम्